श्रीसुगौवाच सत्यं समीक्षाब्दि भवो न केन्दुभिः हतस्वधा मद्युदिराकृतो आवृतोऽभ्यगात् मरीचिमिश्रा ऋषयो बृहद्व्रताः सनन्दनाद्या नरदेव योगिनः वेदोपवेदाः निजमान्विता यमा तर्केधिकासाङ्गपुराणसंहिताः ये चापरे योगसमीरदीहीभिद ज्ञानाग्निना रंधितकर्मकल्मषाः ववन्दिरेतत्स्वर्णानुभावतः स्वायम्भुवं दामगता अकर्मकम् आतांघ्रये प्रोन्नमिताय विष्णोः उपाहरत्पद्मभवो अर्घणोदकम् समर्च्य भक्त्याभ्यगृणा शुचिश्रवाः यन्नापि पङ्केरुगसंधवः स्वयम् धातुकमण्डलुजलम् तदुरुक्रमस्य पादावनेजन पवित्रतया नरेन्द्र स्वर्धुन्यभून्नभसिसा पतति निमार्ष्टि लोकत्रयम् भगवतो विशदेव कीर्तिः ब्रह्मादयो लोकनाथाः स्वनाथाजे यवसमादृताः सानुगा बलिमाजक्रुः संक्षिप्ताप्त विभूतये तोजैः समर्घणैः स्रग्भिः दिव्यगन्धानुलेपनैः धूपैर्दीपैः सुरभिभिः लाजक्षत फलाङ्कुरैः स्तवनैः जप जगशब्दैश्च तद्वीर्ये महिमाङ्गितैः नृत्यवादित्रगीतैश्च शङ्खदुन्दुभिनिस्वनैः जम् जाम्बवान् ऋक्षराजस्तु भेरी शब्दैः मनोजवः विजयम् दिक्षु सर्वासु महोत्सवम् अघोषयत् महीम् सर्वाम् कृताम् दृष्ट्वा त्रिपदव्याजयाञ्छया ऊजस्वभर्तुरसुरा दीक्षितस्याप्त्यमर्षिताः नवा अजम् ब्रह्मबन्धुः विष्णुर्मायाविनाम् वरः द्विजरूपः प्रतिच्छन्नो देवकार्यम् चिकीर्षति अनेन याचमानेन शश्रुणा शत्रुणा वटुरूपिणा सर्वस्वम् नो हृतम् भर्तुः न्यस्तदण्डस्य बर्हिषि सत्यव्रतस्य सततम् दीक्षितस्य विशेषतः नानृतम् भाषितुम् शक्यम् ब्रह्मण्यस्य दयावतः तस्मादस्य वधो धर्मो भर्तुः शुश्रूषणम् च नः इत्याजुधानि जगृहु दुर्बलेः जगृगुः बलेः अनुसरासुराः ते सर्वे वामनम् हन्तुम् शूलपट्टिशपाणयः अनिच्छतो बले राजन्ने प्राद्रवम् जातमन्यवः तानभिद्रवतो दृष्ट्वा दिति चानेकपाम् नृपे प्रगस्यानुचरा विष्णुः प्रत्यषेधन्नुदायुधाः नन्दस्वनन्दोऽथ जयो विजयः प्रबलो बलः कुमुदः कुमुदाक्षश्च विश्वत्सेनः पदत्रिराट् जयम् तथाकाशुतदेवश्च पुष्पदम् दोत सान्वयः सर्वे नागायुधप्राणाः चमुन्ते दघ्नुरासुरीम् हन्यमानान् स्वकाम् दृष्ट्वा पुरुषानुचरैर्बलिः वारजामाव संरब्धान् काव्यशापम् अनुत्तमान् हे विप्रदीप्ते हे राहो हे नेमे श्रूयताम् वदः मायुध्यद निवर्तध्वम् मनः कालोऽयमर्थकृत् यः प्रभुः सर्वभूतानाम् सुखदुःखोपपप्तजे तम् नातिवर्तितुम् दैत्यः पौरुषेः ईश्वरः पुमान् यो नो भवाय प्रागासीत अभवाज दिवोगसाम् सदेव भगवानद्य वर्तते तद्विपर्ययम् बलेन पतिभिर्बुद्ध्या दुर्गैः मन्त्रौषधादिभिः सामाधिभिरुपादीश्च कालम् नाप्येदिवि जनः भवद्भिः निर्जिता ह्येते बहुशो अनुचरा इवे अनुचरा हरेः दैवेन दैवेनर्धैस्तयेवाद्ययुधि जित्वा वदन्तिनः एतान् वयम् विजेष्यामो यदि दैवम् प्रसीदति तस्मात्कालम् प्रतीक्षद्वम् यो आनो अर्थत्वाय कल्पते श्रीसुग उवाच पत्युः निगदितम् श्रुत्वा दैत्यदानवयूधवाः रसाम् निर्विविशौ राजन् विष्णुपार्षदताडिताः अथ तार्क्ष्यसुतो ज्ञाप्त्वा विराट् प्रभुजिकीर्षयाम् चिकीर्षितम् बबन्ध वारुणैः पाशैः बलिम् सौत्येहनि कृतौ हाहाकारो महानासी रोदस्योः सर्वतो दिशम् गृह्यमाणे असुरपतो विष्णुना प्रभविष्णुना तम् बद्धम् वारुणैः पाशैः भगवानाह वामनः नष्टश्चयम् स्थिरप्रज्ञम् उदारि गजसम् नृप पदानि त्रीणि दत्तानि भूमेर्मह्यम् तयासुरे द्वाभ्याम् क्रान्ता मही सर्वा तृतीयम् उपकल्पजे यावत् तपत्यसौ गोभिः यावदिन्दुः समीः सहेषुभिः सहोढुभिः यावत् वर्षति पर्जन्यस्तावती भूरियम् तवे पदैकेन मजाक्रान्तो भूलोकः कम् दिशस्तनोः
सल्लोकस्तु द्वितीयेन पश्चदस्ते समाप्तना प्रतिश्रुतमदातुस्ते निरजे वासयिष्यते विषत्वं निरजं तस्मात् गुरुणा चानुमोदितः वृथा मनोरथस्तस्य दूरे स्वर्गपदत्यदः प्रतिश्रुतस्यादानेन योर्थिनं विप्रलम्भते गे विप्रलब्धो ददामीति त्वजाहं चाढ्यमाणिना तद्वलीकफलं भुङ्क्षे निरजं कवचित्समाः।